जतुं यस्त्रिपुरं हरेण हरिणा व्याजात् बलिं बध्नता स्त्रष्टुं वारिभवोद्भवेन भुवनं शेषेण धर्तुं धरम् पार्वत्या महिषासुरप्रमथने सिद्धाधिपैः सिद्धये व्यातः पञ्चशरेण विश्वजितये पायात् स नागाननः विघ्नध्वान्तनिवारणैककरणिर्विघ्नाटवीहव्यवात् विघ्नव्याकुलाभिमान गरुडो विघ्नेभ पञ्चाननः विघ्नोत्तुङ्गगिरिप्रभेदनपविर्विघ्नाम्बुधेर्वादवो विघ्नाघोरघनप्रचण्डपवनो विघ्नेश्वरः पातु नः खर्वं स्थूलतनुं गजेन्द्रवदनं लम्बोदरं सुन्दरं रस्यन्दन्मदगन्धलुब्धमधुपव्यालोलगण्डस्थलं दन्ताघातविदारितारिरुधिरैः सिन्दूरशोभाकर वन्दे शैलसुतासुतं गणपतिं सिद्धिप्रदं कामदं गजाननाय महसे प्रत्यूहतिमिरच्छिदे अपार करुणापूरतरङ्गितदृशे नमः अगजानन पद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानामेकदन्तमुपास्महे श्वेताङ्गं श्वेतवस्त्रं सितकुसुमगणैः पूजितं श्वेतगन्धैः क्षीराब्धौ रत्नदीपैः सुरनरतिलकं रत्नसिंहासनस्थम् दोर्भिः पाशाङ्कुशाब्जाभयवरमनसं चन्द्रमौलिं त्रिनेत्रं ध्यायेच्छान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नम् आवाहयेतं गणराजदेवं रक्तोत्पलाभासमशेषवन्दयम् विघ्नान्तकं विघ्नहरं गणेशं भजामि रौद्रं सहितं च सिद्ध्या यं ब्रह्मवेदान्तविदो वदन्ति परं प्रधानं पुरुषं तथान्ये विश्वोद्गते कारणमीश्वरं वा तस्मै नमो विघ्नविनाशनाय विघ्नेशवीर्याणि विचित्रकानि वन्द्यजनैर्मागधकैः स्मृतानि श्रुत्वा समुत्तिष्ठ गजानन त्वं ब्रह्मे जगन्मङ्गलकं कुरुष्व गणेश हेरम्ब गजाननेति महोदर स्वानुभव प्रकाशिन् वरिष्ठ सिद्धि प्रिय बुद्धिनाथ वदन्त एवं त्यजत प्रभीति अनेक विघ्नान्तक वक्रतुण्ड स्वसंजन्यवासिंश्च चतुर्भुजेति कवीश देवान्तकनाशकारिण वदन्त एवं त्यजत प्रभीति अनंत चिद्रूपमयं गणेशं ह्यभेदभेदादिविहीनमाद्यं हृदिप्रकाशस्य धरं स्वधिस्तं तमेकदन्तं शरणं व्रजामः विश्वादिभूतं हृदि योगिनां वै प्रत्यक्षरूपेण विभान्तमेकं सदा निरालम्बसमाधिगम्यं तमेकदन्तं शरणं व्रजामः यदीयवीर्येण समर्थभूता मायतया सन्नचितं च विश्वं नागात्मकं ह्यात्मतया प्रतीतं तमेकदन्तं शरणं व्रजामः सर्वान्तरे संस्थितमेकमूढं यदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं वै तमेकदन्तं शरणं व्रजामः यन्योगिनो योगबलेन साध्यं कुर्वन्ति तं कस्तवनेन नौति अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः देवेन्द्रमौलिमान्दारमकरन्दकणारुणाः विघ्नान् हरन्तु हिरम्बचरणाम्बुजरेणवः एकदन्तं महाकायं लम्बोदरगजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम् यदक्षरपदभ्रष्टं मात्राहीनं च यद्भुवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर जतुं यस्त्रिपुरं हरेण हरिणा व्याजात् बलिं बध्नता स्त्रष्टुं वारिभवोद्भवेन भुवनं शेषेण धर्तुं धरम् पार्वत्या महिषासुरप्रमथने सिद्धाधिपैः सिद्धये व्यातः पञ्चशरेण विश्वजितये पायात् स नागाननः
विघ्नध्वान्तनिवारणैककरणिर्विघ्नाटवीहव्यवात् विघ्नव्याकुलाभिमानगरुडो विघ्नेभ पञ्चाननः विघ्नोत्तुङ्गगिरिप्रभेदनपविर्विघ्नाम्बुधेर्वाडवो विघ्नाघोरघनप्रचण्डपवनो विघ्नेश्वरः पातु नः खर्वं स्थूलतनुं गजेन्द्रवदनं लम्बोदरं सुन्दरम् रस्यन्दन्मदगन्धलुब्धमधुपव्यालोलगण्डस्थलम् दन्ताघातविदारितारिरुधिरैः सिन्दूरशोभाकर वन्दे शैलसुतासुतं गणपतिं सिद्धिप्रदं कामदम् गजाननाय महसे प्रत्यूह किमिरच्चिदे अपार करुणापूरतरङ्गितदृशे नमः अगजानन पद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानामेकदन्तमुपास्महे श्वेताङ्गं श्वेतवस्त्रं सितकुसुमगणैः पूजितं श्वेतगन्धैः क्षीराब्धौ रत्नदीपैः सुरनरतिलकं रत्नसिंहासनस्थम् दोर्भिक्पाशाङ्कुशाब्जाभयवरमनसं चन्द्रमौलिं त्रिनेत्रम् ध्यायेच्छान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नम् आवाहयेतं गणराजदेवं रक्तोत्पलाभासमशेषवन्दयम् विघ्नान्तकं विघ्नहरं गणेशं भजामि रौद्रं सहितं च सिद्ध्या यं ब्रह्मवेदान्तविदो वदन्ति परं प्रधानं पुरुषं तथान्ये विश्वोद्गते कारणमीश्वरं वा तस्मै नमो विघ्नविनाशनाय विघ्नेशवीर्याणि विचित्रकानि वन्दे जनैर्मागधकैः स्मृतानि श्रुत्वा समुत्तिष्ठ गजानन त्वं ब्रह्मे जगन्मङ्गलकं कुरुष्व गणेश हेरम्ब गजाननेति महोदर स्वानुभव प्रकाशिन् वरिष्ठ सिद्धि प्रिय बुद्धिनाथ वदन्त एवं त्यजत प्रभीति अनेक विघ्नान्तक वक्रतुण्ड स्वसंजन्यवासिंश्च चतुर्भुजेति कवीश देवान्तकनाशकारिण वदन्त एवं त्यजत प्रभीति अनंत चिद्रूपमयं गणेशं ह्यभेदभेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधिस्तं तमेकदन्तं शरणं व्रजामः विश्वादिभूतं हृदि योगिनां वै प्रत्यक्षरूपेण विभान्तमेकं सदा निरालम्बसमाधिगम्यं तमेकदन्तं शरणं व्रजामः यदीयवीर्येण समर्थभूता मायतया सन्नचितं च विश्वं नागात्मकं ह्यात्मतया प्रतीतं तमेकदन्तं शरणं व्रजामः सर्वान्तरे संस्थितमेकमूढं यदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं वै तमेकदन्तं शरणं व्रजामः यन्योगिनो योगबलेन साध्यं कुर्वन्ति तं कस्तवनेन नौति अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः देवेन्द्रमौलिमान्दारमकरन्दकणारुणाः विघ्नान् हरन्तु हिरम्बचरणाम्बुजरेणवः एकदन्तं महाकायं लम्बोदरगजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम् यदक्षरपदभ्रष्टं मात्राहीनं च यद्भुवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर जतुं यस्त्रिपुरं हरेण हरिणा व्याजात् बलिं बध्नता स्त्रष्टुं वारिभवोद्भवेन भुवनं शेषेण धर्तुं धरम् पार्वत्या महिषासुरप्रमथने सिद्धाधिपैः सिद्धये ध्यातः पञ्चशरेण विश्वजितये पायात् स नागाननः विघ्नध्वान्तनिवारणैककरणिर्विघ्नाटवीहव्यवात् विघ्नव्याकुलाभिमानगरुडो विघ्नेभ पञ्चाननः विघ्नोत्तुङ्गगिरिप्रभेदनपविर्विघ्नाम्बुधेर्वाडवो विघ्नाघोरघनप्रचण्डपवनो विघ्नेश्वरः पातु नः
खर्वं स्थूलतनुं गजेन्द्रवदनं लम्बोदरं सुन्दरम् रस्यन्दन्मदगन्धलुब्धमधुपव्यालोलगण्डस्थलम् दन्ताघातविदारितारिरुधिरैः सिन्दूरशोभाकर वन्दे शैलसुतासुतं गणपतिं सिद्धिप्रदं कामदम् गजाननाय महसे प्रत्यूहतिमिरच्चिदे अपार करुणापूरतरङ्गितदृशे नमः अगजानन पद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानामेकदन्तमुपास्महे श्वेताङ्गं श्वेतवस्त्रं सितकुसुमगणैः पूजितं श्वेतगन्धैः क्षीराब्धौ रत्नदीपैः सुरनरतिलकं रत्नसिंहासनस्थम् दोर्भिक्पाशाङ्कुशाब्जाभयवरमनसं चन्द्रमौलिं त्रिनेत्रम् ध्यायेच्छान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नम् आवाहयेतं गणराजदेवं रक्तोत्पलाभासमशेषवन्दयम् विघ्नान्तकं विघ्नहरं गणेशं भजामि रौद्रं सहितं च सिद्ध्या यं ब्रह्मवेदान्तविदो वदन्ति परं प्रधानं पुरुषं तथान्ये विश्वोद्गते कारणमीश्वरं वा तस्मै नमो विघ्नविनाशनाय विघ्नेशवीर्याणि विचित्रकानि वन्दे जनैर्मागधकैः स्मृतानि श्रुत्वा समुत्तिष्ठ गजानन त्वं ब्रह्मे जगन्मङ्गलकं कुरुष्व गणेश हेरम्ब गजाननेति महोदर स्वानुभव प्रकाशिन् वरिष्ठ सिद्धि प्रिय बुद्धिनाथ वदन्त एवं त्यजत प्रभीति अनेक विघ्नान्तक वक्रतुण्ड स्वसंजन्यवासिंश्च चतुर्भुजेति कवीश देवान्तकनाशकारिण वदन्त एवं त्यजत प्रभीति अनंत चिद्रूपमयं गणेशं ह्यभेद भेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधिस्तं तमेकदन्तं शरणं व्रजामः विश्वादिभूतं हृदि योगिनां वै प्रत्यक्षरूपेण विभान्तमेकं सदा निरालम्बसमाधिगम्यं तमेकदन्तं शरणं व्रजामः यदीयवीर्येण समर्थभूता मायतया सन्नचितं च विश्वं नागात्मकं ह्यात्मतया प्रतीतं तमेकदन्तं शरणं व्रजामः सर्वान्तरे संस्थितमेकमूढं यदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं वै तमेकदन्तं शरणं व्रजामः यन्योगिनो योगबलेन साध्यं कुर्वन्ति तं कस्तवनेन नोति अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः देवेन्द्रमौलिमान्दारमकरन्दकणारुणाः विघ्नान् हरन्तु हिरम्बचरणाम्बुजरेणवः एकदन्तं महाकायं लम्बोदरगजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम् यदक्षरपदभ्रष्टं मात्राहीनं च यद्भुवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर इति श्रीगणपतिस्तोत्रं सम्पूर्णम्।